श्रीगुरुभ्यो नमः। हरिः ओम्। अथ प्राधानिकं रहस्यम्। ॐ अस्य श्रीसप्तशतीरहस्यत्रयस्य नारायणऋषिः अनुष्टुप्छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः यथोक्तफलावाप्त्यर्थं जपे विनियोगः। ॐ राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। आराध्यं यन्मया देव्याः स्वरूपं येन च द्विज विधिना ब्रूहि सफलं यथावत् प्रणतस्य मे। ॐ ऋषिरुवाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तो असीति न मे किञ्चित्तवाच्यं नराधिप। सर्वास्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी लक्ष्म्या लक्ष्मस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि। सा भिन्नाञ्जनसङ्काशादंष्ट्राञ्चितवरानना विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्रशिरःखेटैरलङ्कृतश्चतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्त्रजं। सा प्रोवाच महालक्ष्मीं तामसीं प्रमदोत्तमा नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः। तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधातृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्मणि ते ज्ञात्वा योधीते सो अश्नुते सुखम्। तामित्युक्त्वा महालक्ष्मीः स्वरूपमपरं नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ। अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा च धीश्वरी। अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मीः ससज्ज मिथुनं स्वयं हिरण्यगर्भो रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन्विधे विरिञ्चेति धातरीत्याह तं नरं। श्रीः पद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियं। महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च ददामि ते। नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषां महाकाली सितां स्त्रियं। स रुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः सा स्त्री भाषाक्षरास्वरा। सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते। विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा। एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तो न पश्यन्ति नेतरे तद्विदो जनाः। ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीं नृपस्त्रीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं स्वरया सह सम्भूय
असूय विरिञ्चो अण्डमजीर्जनत विबिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादि कार्यजातमभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पुपोषका पालयामास तल्लक्ष्म्या सह केशवः संजहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमहीश्वरी निराकारा च साकारा सैव नानाभिधानभृत नामान्तरैर्निरूप्यैषा नाम्ना नान्येव केनचित् इति श्रीप्राधानिकं रहस्यं सम्पूर्णं सत्याः सम्प्रयजमानस्य कामाः। हरिः ओम्। अथ वैकृतिकं रहस्यम्। ओम ऋषिरुवाच त्रिगुणा तामसी देवी सात्विकी या त्रिदोदिता सा शर्वा चंडिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरेरुक्ता महाकाली तमोगुणा मधुकैटभनाशार्थं यां तुष्टा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दर्शनदंष्ट्रा सा भीमरूपापि भूमिप रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः खड्गपाणगदाशूलचक्रशङ्खभुशुण्डिभृत परिघं कार्मुकं शीर्षं निश्चोत्तद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम् सर्वदेव शरीरेभ्यो या आविर्भूता अमितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान् महिषमर्दिनी श्वेतानना नीलभुजा सुश्चेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजङ्घोरुन्मुदा सुचित्रजघना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र भक्षन्ते दक्षिणाधःकरक्रमात् अक्षमालाजकमलं बाणोऽसि कुलिशं गदा चक्रं त्रिशूलं परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्म चापं नापानपात्रं कमण्डलुः अलङ्कृतभुजामेभिरायुधैः कमलासनां सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजये सर्वलोकानां स देवानां प्रभुर्भवेत् गौरी देहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिभर्हिणी दधौ चाष्टभुजा बाणान् मुसले शूलचक्रभृत शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथिने देवी शुम्भासुरनिवर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिवा उपासनं जगन्मातुः पृथगासां निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयं विरिञ्चिः स्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवदात्रयम् अष्टादशभुजा मध्ये वामे चास्मदशानना दक्षिणे अष्टभुजा लक्ष्मीर्महतीति समर्चयेत अष्टादशभुजा चैषा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यु च सम्पूज्यौ सर्वारिष्टप्रशान्तये यदा चाष्टाभुजा पूज्या शुम्भासुरनिभर्हिणी नमास्याः शक्तयः पूज्यास्तदा रुद्रविनायकौ
नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिष्मर्दिनी महालक्ष्मी महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजये जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैर्गन्धपुष्पैस्तथाक्षतैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप बलिमांसादिपूजेयं विप्रवर्ज्यामयेरिता तेषां किल सुरामांसैर्नोक्तां पूजां नृप क्वचित् प्रणमाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे अग्रदो देवाश्छिन्नशीर्षं महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरदस्यूहं समग्रं धर्ममीश्वरं वाहनं पूजयेद्देव्या धृतं येनाचराचरं कुर्याच्चस्तवनं धीमांस्तस्या एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा सुविधचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिरः चरितार्थं तु न जपेज्जपं छिद्रमवाप्नुयात् प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापये जगद्धात्रीं मुहुर्मुहुरतन्द्रितम् क्षमापये जगद्धात्रीं मुहुर्मुहुरतन्द्रिताः प्रतिश्लोकं च जुह्वयात् पायसं तिलसर्पिषा जुहुयास्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः भूयो नाम पदैर्देवीं पूजये सुसमाहितः प्रयतः प्राञ्जलिः प्रौहः पुण्य प्रणम्यारोप्य चात्मनि सुचिरं भावयेदीशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेत् भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयेत् नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्वास्य पुण्यानि निर्देहत् परमेश्वरे निर्दहे भस्मीकृत्वास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति श्रीवैकृतिकं रहस्यं सम्पूर्णं सत्याः सन्तु यजमानस्य कामाः हरिः ओम्। अथ मूर्तिरहस्यम् ओं ऋषिरुवाच ओं नंदा भगवती नाम या भविष्यति नंदजा सुता वा पूजिता भक्त्या वशीकुर्यात् जगत्त्रयं कनकोत्तमकान्तिः सा सुकान्ति कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्देरलङ्कृतचितप्रभो चतुर्भुजा इंदिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहं रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिं नारी वानुरुक्ता देवी भक्तं भजेज्जनं वसुधैव विशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ कर्कशावती कान्तौ तौ सर्वानन्दपयोनिधि भक्ता सम्पाययेत् देवी सर्वकामधुगौ स्तनौ
खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगीश्वरीति च अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम् इमां यः पूजयेद्भक्त्या स व्याप्नोति चरचराचराचरम् अधीते इमं नित्यं रक्तदन्त्यावपुस्तवं तं सा परिचरेद्देवी पतिं प्रियमिमाङ्गना शाकाम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभस्त्रिपरी विभूषिततनूदरी सुकर्कशसमोत्तुङ्गौ वृत्तपीनहस्तने मुष्टिं श्रीमुखापूर्णं कमलं कमलालया पुष्पपल्लवमूलादिफलाढ्यं शाकसञ्चयम् काम्यानन्दरसैर्युक्तं क्षुत्रुण्यत्युपापहमुभयापहं कार्मुकं च सुरत्कान्ति बिभ्रति परमेश्वरी शाकाम्भरी श्रिताक्षी सा नैव दुर्गा सैव दुर्गा प्रकीर्तिता विशोकादुष्टदमनी शमने दुरितापदाम् उमा गौरी सती चण्डी कालिका सा च पार्वती शाकाम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् मनम् अक्षय्यमश्नुते शीघ्रम् अन्नपानामृतं फलम् भीमापि नीलवर्णा सा नौष्टादशनभुवसुरा विशाललोचना नारी वृत्तपीनपयोधरा चन्द्रहासं च डमरुं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रिः सेवोक्ता कामदास्तुता तेजोमण्डलदुर्धर्षा भ्रामरे चित्रकान्तिभृत चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणिः सा महामारीति गीयते इत्येता मूर्तयो देव्या याख्याता वसुधाधिप जगन्मातश्चण्डिकायाः कीर्तिताः कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित् त्वया व्याख्यानं दिव्यमूर्तीनामभीष्टफलदायकम् तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरं सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्यासमैरपि पाठमात्रेण मन्त्राणामुच्यते सर्वकिल्बिषैः देव्या ध्यानं मया ख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वं प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीम् इति श्रीमूर्तिरहस्यं सम्पूर्णम् सत्याः सन्तु यजमानस्य कामाः हरिः ओम्। अथ अपराधक्षमापणास्तोत्रम् अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीम् अनुकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानाद्विस्मृते भ्रान्त्या यन्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां त्वा नमामि परमेश्वरीं यदक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीरितं तदस्तु सम्पूर्णतमं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्
ಯನ್ಮಾತ್ರಾ ಬಿಂದು ಬಿಂದು ದ್ವಿತಯ ಪದ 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 ದ್ವಂದ್ವ ವರ್ಣಾದಿ ವಿಹೀನಂ ಭಕ್ತ್ಯಾ ಭಕ್ತ್ಯಾನುಪೂರ್ವಂ ಪ್ರಸಭಕೃತಿವಾಶಾದ್ ವ್ಯಕ್ತಮಂ ವ್ಯಕ್ತಮಂಬ ಮೋಹ ಅಜ್ಞಾನತೋ ವಾ ಪಠಿತಮಪಠಿತಂ ಸಾಂಪ್ರದಂತೆ ಸ್ತವೇ ಅಸ್ಮಿನ್ ತತ್ಸರ್ವಂ ಸಾಂಗತಾಮಾಸ್ತಾಂ ಭಗವತೆ ವರದೆ ತತ್ಪ್ರಸಾದಾತ್ ಪ್ರಸೀದ ಪ್ರಸೀದ ಭಗವತ್ಯಂಬ ಪ್ರಸೀದ ಭಗವತ್ ಭಕ್ತವತ್ಸಲೆ ಪ್ರಸಾದಂ ಕುರು ಮೇ ದೇವಿ ದುರ್ಗೆ ದೇವಿ ನಮೋಸ್ತುತೆ ಇತಿ ಶ್ರೀ ಅಪರಾಧ ಕ್ಷಮಾಪಣಾ ಸ್ತೋತ್ರಂ ಸಂಪೂರ್ಣಂ ಸತ್ಯಾಸಂತು ಯಜಮಾನಸ್ಯ ಕಾಮಾಃ. ಹರಿ ಓಂ. ಇಲ್ಲಿಗೆ ಶ್ರೀ ದುರ್ಗಾ ಸಪ್ತಶತಿ ಪಾರಾಯಣ ಹಾಗೂ ಅದರ ಕ್ರಮ ಮುಕ್ತಾಯವಾಗಿದೆ. ಇಂತಹ ಸದವಕಾಶವನ್ನು ನವರಾತ್ರಿಯ ಶುಭ ಸಮಾರಂಭದಲ್ಲಿ ಆ ದೇವಿ ಅನುಗ್ರಹಕ್ಕೋಸ್ಕರವಾಗಿ ನನಗೆ ಈ ಒಂದು ಉತ್ತಮ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಂತಹ ಶ್ರೀಮತಿ ಕುಂಕುಮ ಸೌಭಾಗ್ಯವತಿ ಡಾಕ್ಟರ್ ಅನುಪಮಾ ಗುರುರಾಜ್ ಅವರಿಗೆ ನನ್ನ ಸಹೃದಯಪೂರ್ವಕ ಭಕ್ತಿಪೂರ್ವಕ ನಮನಗಳನ್ನು ಸಲ್ಲಿಸ್ತಾ ಈ ಒಂದು ಅಲ್ಪ ಸೇವೆಯನ್ನು ಅಸ್ಮದ್ ಗುರುವಂತರ್ಗತ ಭಾರತೀ ರಮಣ ಮುಖ್ಯ ಪ್ರಾಣಾಂತರ್ಗತ ಶ್ರೀಮದ್ ಹನುಮದ್ ಭೀಮಮಧ್ವಾಂತರ್ಗತ ರಾಮಕೃಷ್ಣ ವೇದವ್ಯಾಸಾತ್ಮಕ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ವೆಂಕಟೇಶನ ಪಾದಾರವಿಂದಗಳಲ್ಲಿ ಭಕ್ತಿಯಿಂದ ಸಮರ್ಪಿಸ್ತಾ ಇದ್ದೇನೆ. ಹರಿ ಓಂ. ಹರಿ ಓಂ. ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಹರಯೇ ನಮಃ. ಹರಯೇ ನಮಃ.